जय श्री कुल देवता। श्री विष्णुवंश रक्षा कवच का श्रद्धा पूर्वक श्रवण करें। भगवान श्री हरि विष्णु के इस कवच के 11 पाठों को सुनने से कुल परिवार की रक्षा, वंश की उन्नति, संकट एवं बाधाओं से मुक्ति, घर में सुख शांति, धन समृद्धि और सभी कामनाओं की पूर्ति होती है। तो आइए प्रारंभ करते हैं इस कवच पाठ को। श्री विष्णुवंश रक्षा कवचम। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्ण करुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्ण करुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि। लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः। कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं। वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः। कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं। तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः। कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं। वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः। कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं। तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः। कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्ण करुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं। वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः। कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं। तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः। कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्ण करुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं। वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः। कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं। तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः। कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्ण करुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। नारायणं नमस्यामि लक्ष्मीकान्तं सनातनं वंशस्य मम रक्षार्थं शरणं मे जनार्दनः। शङ्खचक्रगदापाणिः पद्मनाभो जनार्दनः कुलं मे पातु नित्यं स भक्तानाम् अभयप्रदः। यत्र यत्र मम वंशः तत्र नारायणः स्वयं तस्य स्मरणमात्रेण नश्यन्तु विघ्नराशयः। पितृदेवाः प्रसन्नः स्युर्विष्णुभक्तिप्रभावतः कुलदोषाः प्रशम्यन्तो हरिनाम प्रभावतः। दारिद्र्यं च विनश्येत कलहो नश्यतो क्षणात्। श्रीपतिः कृपया नित्यं कुलं मे मङ्गलं दिशेत्। सन्ततिः सुदृढा भूयात् धर्ममार्गे व्यवस्थिताः। विष्णुभक्तिपरा नित्यं भवन्तु कुलसम्भवाः। आयुः श्रीः यशसः सौख्यं धैर्यं ज्ञानं च सर्वदा। नारायणप्रसादेन कुले मे वर्धतां शुभं। येषां हृदि हरिर्नित्यं तेषां वंशः शुभप्रदः। भक्तिं बुद्धिं च मे देहि श्रीकृष्णकरुणानिधे। नारायणः सदा पातु लक्ष्मीश्च परिरक्षतु। कुलं वंशं च मे नित्यं विष्णुः सर्वत्र रक्षतु। श्री विष्णुवंश रक्षा कवचं श्री विष्णोर्पणमस्तु।